नमः सर्वेभ्यः सुप्रभातञ्च। अथ भारतीये नाट्यशास्त्रे ताळवाद्यविधिः नाम 31तम अध्यायस्य तृतीयभागं शृणुमः। चतस्रः कण्डिकाज्ञेया वर्धमाने प्रयोक्तृभिः विशाला सङ्गतो चैव सुनन्दा सुमुखी तथा। ततः पूर्वा नवकला द्वितीयाष्टकला स्मृता तृतीया षोडशकला द्वात्रिंशच्च तथोत्तरा। उपोहनविधिस्तासामधूना च मयोच्यते। उपोहनं विशालाया कलापञ्चकमेव हि षट्कला सङ्गतायाश्च सुनन्दायाश्च सप्तकं सुमुख्याश्चापवहनं नित्यमष्टकलं भवेत्। आदौ गुरुद्वयं कार्यं चतुर्दशलघून्यथा उपोहने विशालाया पुनरन्ते गुरुस्मृतः। यथा छण्डुं जगति पवलितक दिगिनिगितिति च चतुर्भिरधिकैर्ह्रस्वैर्गुरुत्रयसमन्वितैः सङ्गतायास्तु विज्ञेय उपोहनविधिक्रमात्। यथा छण्डुं जगति पवलितक दिगिनिगितिति छलतिति च चतुर्भिरधिकैरेवं लघुभिर्गुरुसंयुतः सुनन्दाया अपि ज्ञेयो ह्युपोहनविधिर्बुधैः। यथा छण्डुं जगति पवलितक दिगिनिगितिति छलकुचच्छलतिति च षड्विंशति लघूनि स्युः सुमुख्याश्च गुरूणि तु उपोहनविधाने तु ज्ञेयानि मुनिसत्तमाः। यथा छण्डुं जगति पवलितक दिगिनिगितिति छलकुचच्छलतिति छलतिति च उपोह्यन्ते स्वरायेण तेन गीतं प्रवर्तते। तस्मादुपोहनं ज्ञेयं शुष्काक्षरसमन्वितम्। अथवोपोह्यते यस्मात् प्रयोगः सूचनादिभिः तस्मादुपोहनं ह्येतत् गानभाण्डसमाश्रयम्। शम्यातालौ द्विरभ्यस्तौ सन्निपातोऽन्त्य एव च उपोहने विशालायास्तालोऽयं परिकीर्तितः। द्विकलः सङ्गतायाश्च तालश्चाचपुडो भवेत्। तस्याश्च सन्निपातोऽन्ते सुनन्दायास्तथैव च चञ्चत्पुडश्च द्विकलः सुमुख्या स्यादुपोहने। उपोहने द्विरभ्यस्ते ततः कार्या तु कण्डिका। एतान्युपोहनानीह चत्वारि गदितानि तु आनुपूर्व्या प्रयोगं तु कण्डिकानां निबोधत। शम्यातालः पुनः शम्या ततस्तालोलं यथाक्रमं त्रिकलः सन्निपातश्च विशालायाः प्रकीर्तितः। चञ्चत्पुडश्च द्विकलः सङ्गताया अपि स्मृतः। चतुष्कलः सुनन्दाया स एव गदितो बुधैः सन्निपातद्वयोपेदो द्विमात्रस्तु प्रयोक्तृभिः। कार्यश्चतुष्कलो युग्मः सुमुख्याश्च यथाक्रमम्। वर्धमानस्य तालोऽयं कण्डिकानां पृथक् पृथक् मया प्रोक्तः पुनश्चैव संहतानां निबोधत। पूर्वं
पूर्वं विशाला कर्तव्या संगता तदनन्तरं संगतायाग्रहं कृत्वा विशाला पुनरिष्यते कनिष्ठा सारिते तालो यो मया परिकीर्तितः स एव सर्वः कर्तव्यः प्रथमे कण्डिकाद्वये सुनन्दा संगता चैव विशाला च यथोदिता सुनन्दायाग्रहं कृत्वा ततश्चैव प्रयोजयेत् मध्यमा सारिते तालो यो मया परिकीर्तितः सोऽस्य त्रयस्य कर्तव्यः सुनन्दाद्यस्य योक्तृभिः सुमुखी च सुनन्दा च संगता प्रथमा तथा सुमुख्यास्तु ग्रहं कृत्वा यथोक्तं सम्प्रयोजयेत् ज्येष्ठा सारितके तालो निःशब्दशब्दवांस्तथा स सर्व एव कर्तव्यो बुधैश्चतस्रनामपि संयोगे कण्डिकानां तु तालोऽयं परिकीर्तितः एवमासां समायोगात् वर्धमानगमिष्यते बालं नवकलं ज्ञेयं दशसप्तलयान्तरं मध्यमं तु त्रयस्त्रिंशत्पञ्चषष्टिस्तथोत्तरं कलानां वृद्धिमासाद्य स्वक्षराणां च वर्धनात् लयस्य वर्धनात् चापि वर्धमानकमुच्यते आसारितेषु गीतेषु वर्धमानेषु चैव हि द्विगुणस्तालयोगेन कार्यो ह्यक्षरजो विधिः समाप्तावन्दरसितः सन्निपातो यदा भवेत् अन्त्याकला द्विमात्रा तु तदा ज्ञेया प्रयोक्तृभिः एवमेतन्मया प्रोक्तं वर्धमानस्य लक्षणम् आसारितानां वक्ष्यामि विस्तरं लघुलक्षणम् अन्यूनायां कलायां तु ध्रुवं प्राज्ञो निवेशयेत् अथ तालाक्षरवशात् शेषान् पादांश्च योजयेत् प्लुते लघ्वक्षरे चैव ध्रुवे साम्या न विद्यते त्रिभिः पादे समत्वम् उपनीयते तालैश्च सन्निपातैश्च शम्याभिश्च ध्रुवेण च कनिष्ठा सारितं कार्यं मध्यमं ज्येष्ठमेव च द्विगुणोत्तरया वृद्ध्या ह्यस्यैव तु मध्यमं विधातव्यं प्रस्तारेण कलानां शम्यातालान्तरोपेतम् पूर्वं शम्या कार्या द्विकलस्तालकलाद्वये शम्या पुनरेककलस्तालस्त्रिकलः स्यात् सन्निपातश्च त्रिकलोऽन्यस्मिन् तालः शम्येककलाकलाद्वये तालः द्विकला च पुनः शम्या तालः कलिगश्च कर्तव्यः त्रिकलश्च सन्निपातो भूयो विधिरेष एव कर्तव्यः द्वादशकलास्तृतीये तस्यान्ते सन्निपातश्च प्रथमस्त्वष्टकलः स्यात् द्वादशकलिकौ तथा परौ ज्ञेयौ अन्त्यश्च सन्निपातो मध्यस्यासारितस्योक्तः ये पूर्वमङ्गुलीकृता प्रवेशनिष्क्रामसज्ञया गतिताः ते सर्वे कर्तव्या मध्ये त्वासारिते तज्ञैः अथ ज्येष्ठ तु कर्तव्यं शम्यातालकलान्वितं शरीरं हि बुधैर्नित्यं पञ्चषष्टिकलान्वितं तस्या वा बोधनिष्क्रामो विक्षेपोऽथ प्रवेशनं
अङ्गुलीनां तु कर्तव्यं कलामानं च दुष्कलम् पूर्वं शम्या कार्या च दुष्कलो वै भवेत् ततस्तालः शम्या च दुष्कला स्यात् तालो द्विकलस्तथा चैव कार्यश्च सन्निपात्योऽपि षट्कलश्च तालः स्यात् द्विकला च पुनः शम्या च दुष्कलः स्यात् पुनस्तालः शम्या च दुष्कला स्यात् तालो द्विकलस्ततश्च कर्तव्यः पुनरेव सन्निपातश्च षट्कलः संविधातव्यः विधिरेष एव कृष्णः तृतीयेऽपि सन्निपातोऽन्ते पुनरेवैषामङ्गुलिविक्षेपान् सम्प्रवक्ष्यामि पूर्वं शम्या तथा वापो निष्क्रामश्च ततः पुनः विक्षेपोऽधः पुनस्ताल पुनरावाप एव च अनामिका कनीयस्योर्निष्क्रामश्च पुनस्तयोः द्वाभ्यां सहैव विक्षेपः शम्या चावाप एव च मध्यमायां ततस्तालो विक्षेपोऽधः प्रवेशनम् आवापश्च ततः कार्यस्तर्जनी निष्क्रमः पुनः विक्षेपश्च पुनः कार्यः सन्निपातस्तथैव च कला सप्तदशोपेतः सन्निपातो भवेदयम् आवापश्च पुनः कार्यः कनीयस्याच्च निर्गमः विक्षेपश्च प्रवेशश्च त्वावापश्च ततः पुनः अनामिका कनीयस्योस्ततस्तालो भवेत् पुनः विक्षेपेऽधः पुनस्ताभ्यां विक्षेपश्च पुनस्ताभ्यां ततः शम्या प्रकीर्तिता आवापश्च पुनः कार्यो मध्यमा निष्क्रमः पुनः विक्षेपश्च पुनः कार्यस्ततस्तालं नियोजयेत् आवापश्च पुनः कार्यस्तर्जनी निर्गमः पुनः विक्षेपः पञ्चदशकः शम्यया सह कीर्तितः आवापश्च कनीयस्यास्ततस्तालं नियोजयेत् विक्षेपश्च प्रवेशश्च पुनरावाप एव च प्रवेशिन्या च निष्क्रामो विक्षेपश्च पुनः स्मृतः सन्निपातस्ततश्चैव चतुर्विंशतिको भवेत् तृतीयः सन्निपातस्य त्वेष एव विधिः स्मृतः एवं ज्येष्ठस्य विज्ञेयस्तालो गति विकल्पितः प्रथमः षोडशकलश्चतुर्विंशतिकस्तथा द्वितीयश्च तृतीयश्च सन्निपातकलाधिकः प्रत्येकं पदनान्येषु दश सप्त भवन्ति शम्यातालकृतानिह सन्निपातकृतानि च षट्शम्यमष्टतालं त्रिसन्निपातं त्रिवस्तु चाप्येवं सप्तदशपादयुक्तं विद्यादासारितं सर्वम् आसारितानामित्येवम् गदितं लक्षणं मया गीतानां वस्तुकानां च प्रयोगः परिकल्प्यते अतः परं प्रवक्ष्यामि गीतकानां तु लक्षणं सर्वेषामेष गीतानां वस्तुष्ववयवेष्वपि विविधैकवृत्तानि त्रीण्यङ्गानि भवन्ति एककन्तु विदार्येकाते चोभे विविधं स्मृतम् षट्परं त्रिवरं वृत्तम्
प्रवृत्तं व्यङ्गं संहरणं च तत् विवधैककयोः प्रायो मद्रगेतु प्रयोजनं प्रकृत्याश्चापि वस्त्वर्थे पादे रोविन्दकस्य च रोविन्दकोत्तराभ्यां तु वृत्तमूल्योऽप्यके तथा पाणिकायां बहिर्गीते लास्ये चैव प्रकीर्तितं प्रवृत्तम् अवगाढं च द्विविधं वृत्तमुच्यते आरोहित्वा चावगाढं प्रवृत्तम् अवरोहतः आरोहणं च द्विविधं तथा चैवावरोहणं न्यासापन्यासविहितं मार्गान्तरकृतं तथा त्र्यवरेकादशपरा विदार्यः परिकीर्तिताः चतुर्विंशतिरेतासां प्रमाणं परमं स्मृतम् अभ्यर्थार्थतृतीया च सन्निपातप्रमाणतः उल्लोप्यके विदारीतु स्मृता वैहायसे तथा विविधेन च ताः कार्या युग्मवृत्तेन चैव हि निह्यर्थसन्निपाते स्या भवेदङ्गसमापनम् मद्रकोल्लोप्यके चैव तथा चैवापरान्तकम् प्रकर्यो वेनकं चैव रोविन्दकमथोत्तरम् द्विविधं मद्रकं ज्ञेयं चतुर्वस्तु त्रिवस्तु च शीर्षकेन समायुक्तं तत्तु ज्ञेयं त्रिवस्तुकं पञ्चषट्सप्त वापि स्युः शीर्षकं चापरान्तके प्रकर्यामथ चत्वारि त्रीणि चाभ्यधिकानि वा प्रकर्यास्तु प्रकीर्णत्वादातृप्यमिति वर्णितं रोविन्दकं तु सप्ताङ्गं षोडशाङ्गं परं स्मृतं पादौ द्वौ समवर्णौ तु एककावत्र कीर्तितौ प्रवृत्तं विविधं चापि तस्य द्वादौ प्रयोजयेत् आकारश्चास्य मध्ये स्यात् आकारश्चान्तकस्मृतः अविकल्पितमङ्गेस्य शीर्षकं सम्प्रयोजयेत् सप्ताङ्गं द्वादशाङ्गं वा प्रोक्तमो वेनकं बुधैः तत्र द्व्यन्तं तु सप्ताङ्गं त्र्यन्तं द्वादशकं स्मृतम् पातः सन्धिर्माशखातो वज्रं सम्पिष्टकं तथा शीर्षकं चतुरश्रं च तथा चैवोपवर्तनम् उपपादः प्रवीण्यौ च द्व्यङ्गं संहरणं तथा अङ्गानि द्वादशाङ्गस्य स्मृतान्यो वेनकस्य च सम्पिष्टकोपपादाभ्यां प्रवेणीभ्यां च वर्जितम् उपवर्तनहीनं च सप्ताङ्गं परिकीर्तितम् निवर्तनं च सप्ताङ्गे तुल्यवर्णपदं स्मृतम् अन्तयोर्द्वादशाङ्गे तु तथान्यपदमिष्यते उल्लोप्यकेऽपि चाङ्गानामेष एव विधिस्मृतः स्थितं प्रवृत्तं च तथा महाजनिकमेव च त्र्यङ्गोऽन्तः स्यात् तथा द्व्यङ्गो महाजनिकवर्जितः स्थितप्रवृत्तसंयोगादेकाङ्गो वापि कीर्त्यते
एकाङ्गे संविधातव्यं जनिगमेव तु द्व्यङ्गं स्थितं प्रवृत्तं वा प्रेककाङ्गं प्रकीर्तितम् द्व्यङ्गे व्याससमासाभ्यां ध्रुवा धातुविधि द्व्यङ्गे व्याससमासाभ्यां ध्रुवा धातुविति स्मृतः ओवेणगस्य संहारो द्व्यङ्ग एकाङ्ग एव च एकको विविधोपवावि कार्यो द्व्यङ्गे बुधे सदा चतुरश्रस्तथा त्रिस्रो मिश्रश्चैव मिश्रश्चान्तः प्रकीर्तितः नादौ न मध्ये संहारो नित्यं चैव प्रयुज्यते उल्लोप्यगं षड्डवरं विंशत्यङ्गं परं स्मृतं तत्र संहरणं कार्यं मुखप्रतिमुखान्वितं वैहायसिकसंयुक्तं तेनापि च विवर्जितं त्रिष्वङ्गेष्वरं ज्ञेयं परं स्यात् द्वादशस्वपि एकाङ्गं षट्परं ज्ञेयं वैहायसिकमेव च अस्य चाङ्गत्रयेतीते प्रयोगमुपपादयेत् उल्लोप्यकोत्तराभ्यां तु मुखप्रतिमुखे स्मृते ततोऽङ्गानां समासो वा विस्तरो वा विधीयते मुखप्रतिमुखे चैव ज्ञेये विवधसंज्ञके वृत्तं प्रतिमुखे च स्यादनयोस्तु समासतः उल्लोप्यके तथा शाखा सूत्तरे चापरान्तके प्रतिशाखा तथा चैव सवर्णान्यपदा स्मृता उत्तरं द्वादशपरं षडङ्गावर उत्तरं द्वादशपरं षडङ्गावरमिष्यते आकारपातहीनेन समं गोविन्दकेन च अन्ते चाथ विशेषेण स्थाप्यं मध्ये च शीर्षकम् एवम् अङ्गविधिः कार्यः सप्तरूपे प्रयोक्तृभिः इति भारतीये नाट्यशास्त्रे तालवादिविधिः नाम 31तम अध्यायस्य तृतीयभागः समाप्तः। धन्यवादः।